संख्या संख्या एकम एकम द्वे द्वे त्रीणि त्रीणि चत्वारि चत्वारि पञ्च पञ्च षट् षट् सप्त सप्त अष्ट अष्ट नव नव दश दश वदतु। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश उत्तमम् उत्तमम्। एकादश एकादश द्वादश द्वादश त्रयोदश त्रयोदश चतुर्दश चतुर्दश पञ्चदश पञ्चदश षोडश षोडश सप्तदश सप्तदश अष्टादश अष्टादश नवदश नवदश विंशतिः विंशतिः वदतु। एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश नवदश विंशतिः उत्तमम्। एकविंशतिः एकविंशतिः द्वाविंशतिः द्वाविंशतिः त्रयोविंशतिः त्रयोविंशतिः चतुर्विंशतिः चतुर्विंशतिः पञ्चविंशतिः पञ्चविंशतिः षड्विंशतिः षड्विंशतिः सप्तविंशतिः सप्तविंशतिः अष्टाविंशतिः अष्टाविंशतिः नवविंशतिः नवविंशतिः त्रिंशत् त्रिंशत् वदतु। एकविंशतिः द्वाविंशतिः त्रयोविंशतिः चतुर्विंशतिः पञ्चविंशतिः षड्विंशतिः सप्तविंशतिः अष्टाविंशतिः नवविंशतिः त्रिंशत् उत्तमम्।